स्वागतं निवेदयामि। पुनः विभिन्न अध्यापकाः अध्यापिकाः च कार्यक्रमे अस्मिन् उपस्थिताः सन्ति। तेषां कृते अपि हार्दं स्वागतम् अस्ति। पुनः कार्यक्रमे अस्मिन् ये श्रोतारः शोधछात्राः प्राक्तनछात्राः च सन्ति तेषामपि कार्यक्रमे अस्मिन् हार्दं स्वागतम्। धन्यवादः। अधुना कार्यक्रमस्य आरम्भः मङ्गलाचरणेन भविष्यति। अहं मङ्गलाचरणं कर्तुं सर्वदर्शनविभागस्य द्वितीयषाण्मासिकस्य छात्रः गिरिराज शर्मा हातम् आह्वयामि। नमो नमः। एतत् वीडियो ओपन करोतु। ठीक है सर, आ रहा है। हम करोतु। ओम मंगलम भगवान विष्णु मंगलम करुणध्वज मंगलम पुंडरीकाक्षं मंगलायतनो हरे। ओम स्वस्ति न इंद्रो वृद्धशरावाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातुं प्रेषादश्वामारुतः कृष्णेमातरः शुभं जावानो वेदते खुजगमायाः अग्ने जिह्वामानवाः सूरचक्षासो विश्वेनो देवा अवशागमन्निः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनोऽव्यशेमाहि देवाहितं जदायुः शतमिन्नु शरदो अन्तिदेव जतरा नश्चकरा जरसन्तानूनाम् पुतरा सोदतरा पितरो भवन्ति मानो मध्यारीरिखाता यर्गन्तोः आदितिद्यौरादितिरन्तरिक्षमादितिर्माता शापिता शापुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जा तामादितिर्जानितुवं द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्ति विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यातः शामीहासे ततो नो अभयं कुरु शन्नः कुर्प्रजाभ्यो भयन्नः पाशुभ्यः हरिः ॐ नमो नमः। धन्यवादः गिरिराज। अधुना आवासीयमाध्यमेन आयोज्यमानाः व्याख्यानमालायाः क्रमशः अद्य चतुर्थदिनमस्ति। तृतीयव्याख्याने महोदयः अत्यन्त सम्यक् रूपेण वेदान्तसारग्रन्थस्य भ्रमणः जगद्भिन्ननिमित्तम् उपादानकारणत्वम् इत्यस्मिन् विषये गतव्याख्याने अवबोधितम्। तस्य एव ग्रन्थस्य अग्रिमविषयस्य जगत्पञ्चीकरणम् इति विषये व्याख्यानं प्रददातुम् अहं महोदयान् अनुरन्धे। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारम् आश्रये भीष्टसिद्धये। उपस्थितेभ्यः सर्वेभ्यः प्रणामाः। पूर्वं
ग्रन्थकारैः आत्मनः जगत्कारणत्वम् उक्तं। तत्र जगदभिन्ननिमित्तोपादानकारणत्वं ब्रह्मणः अथवा परमात्मनः भवति इति उक्तम्। पुनः प्रपञ्चस्य सृष्टिक्रमः कः इति विचारः आरब्धः। आदौ पञ्चभूतानां सूक्ष्मभूतानाम् उत्पत्तिः भवति। तैः सूक्ष्मशरीराणाम् उत्पत्तिर्भवति। इतः परं स्थूलशरीराणाम् उत्पत्तिः उच्यते, किन्तु सूक्ष्मभूतैः स्थूलशरीराणाम् उत्पत्तिः भवितुं नार्हति। अतः आदौ भूतेषु स्थूलत्वं भवेत्। स्थूलभूतैः एव स्थूलशरीराणाम् उत्पत्तिः भवति। अतः अत्र पञ्चीकरणम् इति काचित् प्रक्रिया वर्तते। पञ्चीकरणेन भूतेषु स्थूलत्वम् आयाति। ततः परं स्थूलशरीराणाम् अथवा स्थूलप्रपञ्चस्य उत्पत्तिः कथं भवति इत्युच्यते। अत्र ग्रन्थः अग्रे एवं वर्तते। स्थूलभूतानि तु पञ्चीकृतानि। इदानीं पूर्वं तु यानि भूतानि पञ्चभूतानि उत्पन्नानि तानि सूक्ष्मभूतानि। यदा पञ्चीकरणं भवति ततः परमेव तेषु स्थूलत्वं भवति। अतः पञ्चीकृतानि भूतानि एव स्थूलभूतानि भवन्ति। तर्हि कथं भूतानि पञ्चीकृतानि भवन्ति इति चेत् तत्र पञ्चीकरणं नाम किम् इति अग्रे उच्यते। पञ्चीकरणं तु आकाशादिपञ्चसु एकैकं द्विधा समं विभज्य तेषु दशसु भागेषु प्राथमिकान् पञ्चभागान् प्रत्येकं चतुर्धा समं विभज्य तेषां चतुर्णां भागानां स्वस्वद्वितीयार्धभागपरित्यागेन भागान्तरेषु संयोजनम्। तत्र कश्चन श्लोकः अपि अस्ति पञ्चीकरणविषये। द्विधा विधायतैकैकं चतुर्धा प्रथमं पुनः स्वस्वेतरद्वितीयांशैर्योजनात् पञ्चपञ्चते इति। इयं पञ्चीकरणप्रक्रिया विशिष्य वेदान्तशास्त्रे एव पञ्चीकरणप्रक्रिया प्रतिपाद्यते। एवं भवति अत्र आकाशादिपञ्चसु। इदानीं पञ्च सूक्ष्मभूतानि सन्ति। तेषु एकैकं द्विधा समं विभज्य, आदौ एकैकमपि भूतं द्विधा समं विभज्य इति भूतानां भागद्वयं समानरूपेण भागद्वयं कर्तव्यं। तेन दश भागाः भवन्ति। पञ्चभूतानि सन्ति, एकैकमपि भूतं द्विधा समं विभज्य तेषु दशसु भागेषु, आदौ दश भागाः भवन्ति। तेषु दशसु भागेषु प्राथमिकान् पञ्चभागान्, पुनः तत्र यः प्राथमिकः प्रथमः भागः भवति तत्र पुनः इदानीं दशभागाः सन्ति। तेषु पञ्चभागान् प्राथमिकान् पञ्चभागान् प्रत्येकं चतुर्धा समं विभज्य यः प्रथमः भागः भवति तस्य पुनः चतुर्धा विभागः क्रियते। तेन प्रत्येकं भूतस्य पञ्चपञ्चभागाः कृताः भवन्ति। एकः अर्धभागः, पुनः चत्वारः अष्टमांशभागाः, एवं प्रत्येकमपि भूतस्य पञ्चपञ्चभागाः कृताः भवन्ति। प्राथमिकान् पञ्चभागान् प्रत्येकं चतुर्धा समं विभज्य तेषां चतुर्णां भागानां स्वस्वद्वितीयार्धभागपरित्यागेन। इदानीम् आकाशः अस्ति, आकाशे एकः अर्धभागः अस्ति, पुनः यः अर्धभागः अस्ति तत्र पुनः चतुर्धा विभागः कृतः, तत्र पुनः चत्वारः भागाः सन्ति। तेषां चतुर्णां भागानां द्वितीयार्धभागपरित्यागेन, यः
द्वितीयार्धभागः अस्ति सः तथैव भवति। पुनः प्राथमिकभागस्य प्रथमभागस्य ये चत्वारः भागाः सन्ति तेषां चतुर्णां भागानां भागान्तरेषु द्वितीयार्थपरित्यागेन भागान्तरेषु संयोजनम्। अत्र आकाशस्य यः चत्वारः अष्टमांश भागाः सन्ति तेषु एकः भागः वायौ, पुनः द्वितीयः भागः अग्नौ, तृतीयः भागः जले, चतुर्थः भागः पृथिव्याम्। एवं चतुर्णां भागानामपि इतरेषु चतुर्षु भूतेषु योजनम्। यदा आकाशस्य एकः अंशः एकः भागः वायौ गच्छति तदानीं वायौ विद्यमानः एकः अंशः आकाशे भवति। पुनः अग्नौ एकः भागः गच्छति आकाशस्य, तत्र विद्यमानः अंशः अग्नेः यः अंशः सः पुनः आकाशे भवति। एवं प्रकारेण सर्वमपि भूतं पञ्चभूतात्मकं भवति। आकाश इत्युक्ते केवलं तत्र आकाश एव नास्ति, आकाशे अन्यानि अपि भूतानि चत्वारि अपि भूतानि भवन्ति। एकस्मिन् भागे पूर्णतया आकाशः, अपरस्मिन् भागे अन्यानि चत्वारि भूतानि भवन्ति। एवम् एकं भूतं पञ्चभूतात्मकं भवति। तेन भूतानां स्थूलत्वम् आयाति। अत्र किञ्चित् एकं चित्रमस्ति, तद् दर्शयामि, तेन इतोपि स्पष्टतया ज्ञातुं शक्नुवन्ति। दृश्यते वा? आम् आचार्य, दृश्यते। एतानि पञ्चभूतानि आकाशः, वायुः, अग्निः, पुनः जलं, पृथिवी इति आदौ किं क्रियते? आदौ विभागद्वयं कृतं सर्वत्रापि। अयम् एकः भागः, अयम् अपरः भागः, एवं सर्वेषु भूतेषु भागद्वयं कृतम्। अनन्तरं किं क्रियते? पुनः प्राथमिकान् पञ्चभागान् प्रत्येकं चतुर्धा समं विभज्य इत्युक्तं। पुनः अत्र भागचतुष्टयं कृतम्। एकः भागः आकाशः एवमेव वर्तते, अपरस्मिन् भागे पुनः भागचतुष्टयं कृतम्। अनन्तरं किं क्रियते? अत्र यः आकाशस्य यः भागः भवति सः अत्र गतः। इदानीं वायौ अस्ति आकाशस्य एकः अंशः, पुनः अत्र विद्यमानः अंशः वायोः यः भागः सः अत्र आगतः। एवमेव अत्र विद्यमानः अंशः अत्र गतः, अत्र अग्नौ, पुनः अग्नौ विद्यमानः अंशः अत्र आगतः। तथैव एकः भागः अत्र गतः जले, पुनः जलस्य एकः भागः अत्र आगतः, पुनः अत्र विद्यमानः भागः अत्र योजितः, पृथिव्याः अंशः अत्र योजितः। एवं सर्वेषां भूतानामपि इदानीं पञ्चभूतात्मकत्वं भवति। एतदेव पञ्चीकरणम् इत्युच्यते। तेन सर्वेषु भूतेषु स्थूलत्वम् आगतम्। पूर्वं तु आकाशः सूक्ष्मः आसीत्, इदानीम् अन्यानि अपि भूतानि अत्र योजितानि इति कारणात् अस्य स्थूलत्वम् आगतम्। इतः परम् अत्र स्थूलशरीरस्य उत्पत्तिः एतेभ्यः उच्यते। अतः आदौ स्थूलत्वसम्पादनाय पञ्चीकरणम् उक्तम्। इदानीं प्रश्नः भवति, अत्र अयम् आकाशः इति कथम् उच्यते? यतोहि अत्र चत्वारि पञ्चभूतानि अपि सन्ति, केवलम् आकाशः नास्ति, अन्यानि अपि भूतानि सन्ति इति चेत् अत्र भूयस्त्वम् आकाशस्य वर्तते, आधिक्यम् आकाशस्य। अत्र सम्पूर्णभागे यः आदौ भागद्वयं कृतं तत्र एकः भागः पूर्णतया इदानीम् आकाशरूपेणैव अस्ति। अतः अत्र भूयस्त्वम् आकाशस्य, अतः अयम् आकाशः। अत्र वायोः भूयस्त्वम् अस्ति, अतः अयं वायुः, अयम् अग्निः, इदं जलम्, इयं पृथ्वी इति एतेषाम् एवं रूपेण व्यवहारः भवति। अस्य अप्रामाण्यं नाशङ्कनीयम्। एतत् पञ्चीकरणम् इति कथम् उच्यते? अत्र किमपि प्रमाणमस्ति वा इति चेत् तथा अप्रामाण्यम् इति तु नास्ति,
तथा शङ्का न कर्तव्या, यतोहि त्रिवृत्करणश्रुतेः पञ्चीकरणस्यापि उपलक्षणत्वात्। नाम उपनिषत्सु कुत्रापि पञ्चीकरणम् इति शब्दः नास्ति, किन्तु त्रिवृत्करणम् इति तु अस्ति। त्रिवृत्करणम् उपनिषदि उच्यते, छान्दोग्योपनिषदि त्रिवृत्करणम् उक्तम्। त्रिवृत्करणं नाम अत्र पञ्चभूतानि स्वीकृतानि इति कारणात् पञ्चीकरणम् इत्युच्यते। छान्दोग्ये किमस्ति, आदौ तेजसः उत्पत्तिः उच्यते, अनन्तरं तस्मात् जलस्य उत्पत्तिः, तस्मात् पृथिव्याः उत्पत्तिः इति त्रयाणामेव भूतानां तत्र सृष्टिप्रकरणे विचारः कृतः। आकाशः अपि तत्र नोक्तः, वायुः अपि छान्दोग्ये नोक्तः। तैत्तरीयोपनिषदि पञ्चभूतानामपि उत्पत्तिः श्रूयते। छान्दोग्ये भूतत्रयमेव उक्तम् इति कारणात् तेषां त्रिवृत्करणम् उक्तं। यथा अत्र पञ्चीकरणम् इति पञ्चभूतात्मकम् एकं भूतं पञ्चभूतात्मकं भवति, तद्वत् एकं भूतं भूतत्रयात्मकं भवति चेत् त्रिवृत्करणम् इत्युच्यते। एवं त्रिवृत्करणं छान्दोग्ये उक्तं, तत् एतस्य उपलक्षणं भवति। त्रिवृत्करणम् उक्तमिति कारणात् अस्माभिः पञ्चीकरणमपि स्वीकर्तुं शक्यते। अतः अत्र अप्रामाण्यशङ्का न कर्तव्या इति ग्रन्थकारैः उक्तं। पुनः एतदपि मया उक्तं, पञ्चानां पञ्चात्मकत्वे समानेऽपि तेषु च वैशेष्यात् तद्वादस्तद्वाद इति न्यायेन आकाशादिव्यपदेशः सम्भवति। एतदेकं वैशेष्यात् तद्वादः तद्वादः इति ब्रह्मसूत्रमस्ति। तत्र उक्तरीत्या अत्र आकाशः वायुः इत्यादि व्यपदेशः कथं पञ्चभूतानामपि पञ्चभूतात्मकत्वात् पञ्चीकरणानन्तरं कथम् आकाश इति व्यपदेशः इति चेत् वैशेष्यात् अथवा आधिक्यात् भूयस्त्वात्, यत्र आकाशस्य भूयस्त्वं भवति तादृशं भूतम् आकाशः इत्युच्यते। एवम् अग्नेः भूयस्त्वम् यत्र भवति सः अग्निः इत्युच्यते। एवम् अत्र पञ्चीकरणं। तदानीम् आकाशे शब्दः अभिव्यज्यते, वायौ शब्दस्पर्शौ, अग्नौ शब्दस्पर्श रूपाणि, अप्सु शब्दस्पर्श रूपरसाः, पृथिव्यां शब्दस्पर्श रूपरस गन्धाः। इदानीं आकाशस्य गुणः शब्दः। आकाशस्य केवलम् एक एव गुणः शब्दः भवति, शब्दगुणकम् आकाशम् इति तर्कसङ्ग्रहेऽपि उच्यते। पूर्वमेव कश्चन न्यायः मया उक्तः, कारणगुणाः कार्यगुणान् आरभन्ते इति। कारणे ये गुणाः भवन्ति तेषां गुणानाम् उत्पत्तिः कार्येऽपि भवति। इदानीम् आदौ आकाशस्य उत्पत्तिः भवति, आकाशात् वायोः उत्पत्तिः भवति। अतः वायोः यथा अज्ञानं कारणम्, एवमेव ईश्वरः अपि कारणं, तथैव आकाशः अपि वायोः कारणम्। अतः आकाशे विद्यमानः गुणः शब्दः सः वायुः अपि भवति। एवं वायोः गुणः भवति स्पर्शः, आकाशात् आगतः गुणः शब्दः। एवं वायौ गुणद्वयं भवति, शब्दस्पर्शौ इति गुणद्वयं। पुनः वायुः अग्नेः कारणं भवति, तत्र पुनः परम्परया आकाशोऽपि कारणम्। अतः शब्दः ततः आगतः, पुनः स्पर्शः आगतः, अग्नेः गुणः अस्ति रूपम्। एवम् अग्नौ भवति गुणत्रयं, शब्दस्पर्श रूपाणि। तथैव चतुर्थपर्याये जलस्य उत्पत्तिः भवति, तस्य कारणत्रयं पूर्वं भवति इति कारणात् ततः गुणत्रयम् आगच्छति। पुनः जलस्य गुणः रसः, एवं शब्दस्पर्शरूप रसाः इति चत्वारः गुणाः जले भवन्ति। पञ्चमं भूतं भवति पृथिवी, तत्र पञ्चगुणाः अपि भवन्ति, शब्दस्पर्शरूपरस गन्धाः इति एतेषां पञ्चभूतानाम् अत्र गुणाः। एवं पञ्चीकरणं जातम्। इतः परम् इदानीं सर्वाणि अपि भूतानि स्थूलभूतानि। एतेभ्यः स्थूलभूतेभ्यः स्थूलप्रपञ्चस्य तथैव स्थूलशरीराणाम् उत्पत्तिः भवति। तदग्रे उच्यते, एतेभ्यः पञ्चीकृतेभ्यः भूतेभ्यः भूः, भुवः, स्वहः, महः, जनः, तपः, सत्यम् इत्येतन्नामकानाम् उपरि
विद्यमानानां ब्रह्माण्डस्य उत्पत्तिः अत्र उच्यमाना वर्तते। ब्रह्माण्डे 14 भुवनानि भवन्ति अथवा 14 लोकाः, तेषां लोकानाम् उत्पत्तिः आदौ भवति। तत्र उपरि उपरि विद्यमानाः 7 लोकाः, उपरि उपरि नाम भूलोकात् उपरि पुनः 6 लोकाः सन्ति। भूलोकमपि योजयित्वा 7 लोकाः भवन्ति। तेषां लोकानाम् अत्र नामानि उक्तानि। भूः इत्यनेन अस्माकं मर्त्यलोकः भूलोकः उच्यते। ततः परम् अग्रे अस्ति, उपरि अस्ति भुवः, तत एव स्वहः, महः, जनः, तपः, सत्यम् इति सत्यलोकपर्यन्तं 7 लोकाः सन्ति। सत्यलोकम् इत्यनेन, सत्यलोकः इत्यनेन स्वर्गलोकः उच्यते। एवम् एतेषां लोकानाम् उत्पत्तिः। तथैव अधः अपि 7 लोकाः सन्ति, तेषामपि नामानि उक्तानि। उपरि उपरि विद्यमानानाम् इति 7 लोकाः। ततः एवमेव अतल, वितल, सुतल, रसातल, महातल, पाताल, तलातल नामकानाम् अधो अधो विद्यमानानां लोकानां भूलोकात् अधः एते 7 लोकाः सन्ति, तेषामपि नामानि उक्तानि। एतादृश 14 लोकात्मकस्य ब्रह्माण्डस्य उत्पत्तिः भवति एतैः पञ्चीकृतैः पञ्चभूतैः। पुनः तदन्तर्वर्ति चतुर्विधस्य स्थूलशरीराणाम्, एवमेव स्थूलशरीराणाम् एतेषु लोकेषु ये जीवाः भवन्ति तेषां शरीराणि अपि उत्पद्यन्ते। अत्र जीवाः इत्यनेन केवलं मनुष्याः इति नार्थः। मनुष्याणामेव इदानीं यः मनुष्यः तस्य अग्रिमजन्म पशुजन्म भवितुमर्हति अथवा कीटादिजन्म भवितुमर्हति। अतः जीवाः नाम सर्वे पशवः, देवाः, मनुष्याः, वृक्षाः अपि जीवाः एव। वृक्षादिकमपि कस्यचित् जन्म कर्मानुसारेण वृक्षजन्म अपि कश्चित् प्राप्नोति। तत्रापि भोगः भवति, तत्र सुखं तु न भवति, दुःखमेव प्रायः भवति। एवम् एतेषां सर्वेषां जीवानां स्थूलशरीराणि उत्पद्यन्ते। एते सर्वेपि जीवाः एतेषु लोकेषु भवन्ति। तदन्तर्वर्ति चतुर्विधस्य स्थूलशरीराणां, स्थूलशरीराणि चतुर्विधानि भवन्ति अथवा चतुर्विधभूतग्रामः इत्यपि उच्यते। भूतग्रामशब्देनापि एत स्थूलशरीराणि उच्यन्ते, तानि चतुर्विधानि। तदपि अत्र उक्तं। पुनः तदुचितानाम् अन्नपानादीनां च उत्पत्तिः, एतेषां भोगार्थम् अथवा आहारविशेषादिकमपि व्रीहि अवादिकमपि अत्र उत्पद्यते। चतुर्विध शरीराणि तु, शरीराणाम् अत्र भेदः उच्यते। जरायुज अण्डज उद्भिज्ज स्वेदजाख्यानि। एतदपि प्रायः प्रसिद्धं, पूर्वं श्रुतमेव स्यात्। जरायुजम् अण्डजम् उद्भिज्जं स्वेदजम् इति एतत् स्थूलशरीराणां भेदः। चतुर्विधं भवति स्थूलशरीरं। तत्र जरायुजानि जरायुभ्यो जातानि मनुष्य पश्वादीनि। जरायुः इति शब्दस्य गर्भाशयः इत्यर्थः। ततः तस्मात् जातानि, जरायुभ्यो जातानि मनुष्य पश्वादीनि। मनुष्य पश्वादीनि इत्युक्ते मनुष्य पश्वादीनां शरीराणि। मनुष्यस्य शरीरं यद्भवति तत् जरायुजम् इत्युच्यते। एवमेव पश्वादीनामपि, गौः अथवा शुनकः इत्यादि पशूनामपि यत् शरीरं भवति तत् जरायुजम् इत्युच्यते। एतत् एकः भेदः, स्थूलशरीरस्य एकः भेदः। पुनः अण्डजानि, अण्डेभ्यो जातानि पक्षि पन्नगादीनि। सर्पादिकं वा पक्षी इत्यादिकं भवतु, तेषां यत् शरीरं भवति तत् अण्डात् उत्पद्यते, तानि अण्डजानि स्थूलशरीराणि भवन्ति। पुनः तृतीयम् उद्भिजानि भूमिम् उद्भिज्य जातानि तृणवृक्षादीनि। भूमिम् उद्भिद्य इत्युक्ते भूमौ छिद्रं भवति, भूमिं छिद्रं कृत्वा तृणस्य वा अथवा सस्यादीनाम् उत्पत्तिः भवति। तेषाम् अत्र नाम उक्तं। शरीराणाम् उद्भिज्जानि इति स्थूलशरीराणि। स्वेदजानि, स्वेदेभ्यो जातानि अथवा स्वेद इत्युक्ते जलं, मलिनजलम् इत्यपि वक्तुं शक्यते। तानि भवन्ति यूक मशकादीनि, कीटादीनां
शरीरं स्थूलशरीरं स्थूलशरीराणि स्वेदजानि इत्युच्यन्ते। एवम् अत्र ब्रह्माण्डस्य उत्पत्तिः पुनः स्थूलशरीराणाम् उत्पत्तिः भवति। इदानीं स्थूलप्रपञ्चस्य निरूपणं ग्रन्थकारैः क्रियते। अत्रापि चतुर्विध सकलस्थूलशरीरम् एकम् अनेकबुद्धिविषयतया वनवज्जलाशयवद्वा समष्टिः वृक्षवज्जलवद्वा वेष्टिरपि भवति। एतदस्माभिः पूर्वमपि दृष्टम्। अज्ञानस्यापि भेदः उक्तः, समष्टिः वेष्टिः इति। पुनः सूक्ष्मशरीराणामपि समष्टिः वेष्टिः इति भेदः उक्तः। तथैव अत्र स्थूलशरीराणाम् अथवा स्थूलप्रपञ्चस्यापि एवं समष्टिः वेष्टिः इति भेदः भवति। यदि समष्टिः इत्युच्यते तर्हि एकत्वं, यदि वेष्टिः इत्युच्यते तर्हि अनेकत्वं भवति। तत्र दृष्टान्तः पूर्वोक्तरीत्या स एव दृष्टान्तः तत्रापि उक्तः। एतत् समष्ट्युपहितं चैतन्यं वैश्वानरः विराड् इत्युच्यते सर्वनराभिमानित्वात् विविधं राजमानत्वाच्च। अत्रापि किञ्चित् नाम उच्यते। न सर्वत्र एकेव आत्मा भवति चेतनः, किन्तु शरीरभेदेन अत्र भिन्नानि नामानि उच्यन्ते। अत्र यत् समष्ट्युपहितं चैतन्यं स्थूलशरीराणां समष्ट्युपहितं चैतन्यं वैश्वानरः इत्युच्यते, अथवा अन्यदपि नाम उक्तं विराट् इति। यथा पूर्वं हिरण्यगर्भः इत्युक्तं। सूक्ष्मशरीराणां विषये समष्टिः यदा भवति, समष्ट्युपहितं चैतन्यं यद्भवति हिरण्यगर्भः इत्युक्तम्। एवं कारणशरीरस्य विषये ईश्वरः। एवम् अत्र चैतन्यत्रयं भवति। यदि स्थूलशरीरं पश्यामः तर्हि वैश्वानरः, सूक्ष्मशरीरे अहमिति यस्य अभिमानः भवति सः हिरण्यगर्भः इत्युच्यते समष्ट्यभिप्रायेण। समष्टि इत्युक्ते सर्वेषु स्थूलशरीरेषु यस्य अहम् इति अभिमानः भवति सः वैश्वानरः अथवा विराट् इत्युच्यते। एवम् अत्र स्थूलशरीरे वैश्वानरः, सूक्ष्मशरीरे हिरण्यगर्भः, कारणशरीरे ईश्वरः। एतस्तु समष्ट्यभिप्रायेण उक्तम्। अत्र पुनः अस्य एषा समष्टिः स्थूलशरीरम् अन्नविकारत्वात् अन्नमयकोशः, एतस्य नाम भवति स्थूलशरीरमिति। पुनः अन्नविकारत्वात् अन्नमयकोशः, मया पूर्वमपि उक्तं। पञ्चकोशाः सन्ति। तत्र सूक्ष्मशरीरे कोशत्रयस्य अन्तर्भावः भवति। आनन्दमयकोशः कारणशरीरे भवति। अवशिष्टः अन्नमयकोशः। अन्नमयकोश एव स्थूलशरीरम्। अतः अत्र इदं स्थूलशरीरम् अन्नमयकोशः इत्युच्यते। पुनः स्थूलभोग आयतनत्वाच्च, स्थूलभोगानाम् अत्र आश्रयः भवति स्थूलशरीरम्। अतः स्थूलशरीरम् इत्युच्यते। जाग्रत् इति च व्यपदिश्यते। पुनः अत्र जाग्रदवस्थायामेव स्थूलशरीरस्य कार्यं। स्थूलशरीरं स्वप्नावस्थायां न भवति, एवमेव सुषुप्त्यवस्थायामपि न भवति। जाग्रदवस्थायां स्थूलशरीरेणैव अस्माकं सुखदुःखयोः भोगः भवति। अतः एतस्य जाग्रत् इत्यपि नाम, स्थूलशरीरम् इत्यपि नाम, पुनः अन्नमयकोशः इत्यादि नामानि अत्र उक्तानि। एतद् वेष्ट्युपहितं चैतन्यं विश्व इत्युच्यते। मया गतदिनेपि उक्तमासीत्। अत्र स्थूलशरीराभिमानी वेष्ट्यभिप्रायेण विश्वः इत्युच्यते। एवम् अत्रापि वेष्ट्यभिप्रायेणापि त्रिविधं चैतन्यं भवति एकत्र विश्वः। सूक्ष्मशरीराणां विषये गतदिने अस्माभिः दृष्टं तैजसः इति, पुनः कारणशरीराभिमानी प्राज्ञः इति। अत्रापि अन्य सर्वं समानं। सूक्ष्मशरीर अभिमानं अपरित्यज्य स्थूलशरीरात् प्रविष्टत्वात् अस्यापि एषा वेष्टिः स्थूलशरीरम् अन्यविकारत्वादेव हेतोः अन्नमयकोशः जाग्रत् इति च उच्यते। अत्रापि एतत् समानम्। तदानीम् एतौ विश्ववैश्वानरौ दिग्वात अर्क वरुण अश्विभिः क्रमान् नियन्त्रितेन श्रोत्रादि इन्द्रियपञ्चकेन क्रमात् शब्दस्पर्शरूपरसगन्धान्। अत्र
पुनः पूर्वं ज्ञानेन्द्रियाणि उक्तानि। ज्ञानेन्द्रियाणां सर्वेषामपि इन्द्रियाणां अधिष्ठातारः देवताः भवन्ति। अधिष्ठातारः अथवा इन्द्रियाणां प्रेरकाः देवताः भवन्ति। सर्वाणि अपि इन्द्रियाणि अचेतनानि। अचेतनानां तु स्वयं प्रवृत्तिः न भवति इति कारणात् तत्र चेतनः प्रेरकः कश्चित् देवः भवति। तेषां देवानां नामानि अपि अत्र उक्तानि। दिक् वात अर्क इति दिक् वात अर्क वरुण अश्विभिः। अश्विभिः इत्यनेन अश्विनी कुमारौ इति एते पञ्च देवाः भवन्ति क्रमानियन्त्रितेन श्रोत्रादि इन्द्रियपञ्चकेन। श्रोत्रादीनि ज्ञानेन्द्रियाणि, तत्र क्रमशः श्रोत्रेन्द्रियस्य दिक्, तथैव द्वितीयम् इन्द्रियं भवति ज्ञानेन्द्रियेषु त्वगिन्द्रियं। तस्य त्वगिन्द्रियस्य देवः भवति वातः, वायुः। एवमेव चक्षुरिन्द्रियस्य सूर्यः, वरुणः, अश्विनी कुमारौ इति पञ्च अत्र प्रेरकाः देवाः भवन्ति, अधिष्ठातारः देवताः भवन्ति। तेषां पुनः विषयाः अपि उक्ताः। श्रोत्रेन्द्रियस्य शब्दः, पुनः त्वगिन्द्रियस्य स्पर्शः, चक्षुरिन्द्रियस्य रूपम्, एवं शब्दस्पर्शरूपरस गन्धान् अनुभवतः इति अग्रे सम्बन्धः। एवं स्थूलशरीरेण अत्र यः विश्वः भवति अथवा यः वैश्वानरः भवति, तयोः एतैः ज्ञानेन्द्रियैः स्थूलविषयाणां भोगः भवति इति अत्र उच्यते। एवं ज्ञानेन्द्रियाणां विषये उक्तं, तथैव कर्मेन्द्रियाणां विषयेपि उच्यते। तत्रापि पञ्च देवाः भवन्ति। इन्द्र, उपेन्द्र, यम, प्रजापतिभिः। अग्नि, इन्द्र, उपेन्द्र, यम, प्रजापतिः। अग्निः आदौ वागिन्द्रियस्य देवः भवति। एवमेव वाक्, पाणि, पाद, पायु, उपस्थ इति पञ्च कर्मेन्द्रियाणि भवन्ति। तेषां क्रमशः अत्र अग्नि, इन्द्र, उपेन्द्र, यम, प्रजापति इति पञ्च अधिष्ठातारः देवताः भवन्ति। एतेषां कर्मेन्द्रियाणां विषयाः अपि उच्यन्ते। वचन, आदान, गमन, विसर्ग, आनन्दांश्च अनुभवतः इति अग्रे सम्बन्धः। वचनम् इति वागीन्द्रियस्य विषयः, पुनः आदानं हस्तस्य कार्यं, तथैव गमनं पादस्य इत्यादि रूपेण तत्र कार्याणि, कर्मेन्द्रियाणां कार्याणि उक्तानि। तथैव पूर्वमुक्तमासीत् अन्तःकरणं चतुर्विधमिति। तेषां बुद्धिः, मनः, तथैव चित्तं, पुनः अहङ्कारः इति। तेषामपि अत्र देवाः उच्यन्ते। चन्द्र, चतुर्मुख, शङ्कर, अच्युतैः इति एते अत्र चत्वारः देवाः प्रेरकाः। तेषां क्रमान्नियन्त्रितेन मनोबुद्ध्यहङ्कार चित्ताख्येन अन्तरिन्द्रियचतुष्केन इति अन्तरिन्द्रियचतुष्टयम्। पुनः तेषां विषयाः अपि अत्र उक्ताः। सङ्कल्पः, सङ्कल्पविकल्पात्मकं मनः इति पूर्वमेव उक्तं। निश्चयात्मिका बुद्धिः, पुनः गर्वात्मिका अन्तःकरणवृत्तिः अहङ्कार इत्युच्यते। स्मरणात्मिका अन्तःकरणवृत्तिः चित्तम् इत्युच्यते। सर्वान् एतान् स्थूलविषयान् अनुभवतः इति सम्बन्धः। पुनः अत्रापि पूर्वोक्तरीत्या अनयोः इत्युक्ते विश्ववैश्वानरयोः स्थूलवेष्टिसमष्ट्योः तदुपहित विश्ववैश्वानरयोश्च वनवृक्षवत् तदवच्छिन्न आकाशवच्च जलाशय जलवत् तद्गत प्रतिबिम्ब आकाशवच्च पूर्ववत् अभेदः। एवं पञ्चीकृत पञ्चभूतेभ्यः स्थूलप्रपञ्च उत्पत्तिः। पूर्वोक्तरीत्या अत्रापि विश्ववैश्वानरयोः अभेदः। पूर्वं तैजस हिरण्यगर्भयोः अभेदः उक्तः, तथैव प्राज्ञेश्वरयोः अपि अभेदः उक्तः। एवं समष्टि व्यष्टिभिप्रायेण भेदः तथा अभेदः अपि अत्र भवति इति पूर्वं यः क्रमः उक्तः स एव क्रमः अत्र स्थूलप्रपञ्चस्य विषयेपि उच्यते। ततः परमस्ति एतेषां स्थूलसूक्ष्मकारणप्रपञ्चानामपि समष्टिः एकः महान् प्रपञ्चः भवति। यथा
अवान्तरवनानां समष्टिः एकं महद्वनं भवति, यथा वा अवान्तरजलाशयानां समष्टिः एकः महान् जलाशयः। इदानीं कारणप्रपञ्चः, सूक्ष्मप्रपञ्चः, स्थूलप्रपञ्चः इति प्रपञ्चत्रयम् एतावत्पर्यन्तम् उक्तम्। इतोपि एतेषां त्रयाणामपि प्रपञ्चानां समूहः महाप्रपञ्चः इत्युच्यते। तस्यापि निरूपणं क्रियते एतेषां स्थूल सूक्ष्म कारण प्रपञ्चानां। स्थूलप्रपञ्चे स्थूलशरीरं, पुनः ब्रह्माण्ड इत्यादीनाम् अन्तर्भावः भवति, ब्रह्माण्डस्य अन्तर्भावः भवति। सूक्ष्म प्रपञ्च इत्यनेन सूक्ष्मशरीराणि उक्तानि, कारणप्रपञ्च इत्यनेन अज्ञानमुच्यते। एतेषां प्रपञ्चानामपि समष्टिः यदा समुदायः भवति, समूहः भवति, तदानीम् एकः महान् प्रपञ्चः भवति। यथा तत्र पुनः दृष्टान्तः दीयते, अवान्तरवनानां समष्टिः एकं महद्वनम् इत्युच्यते। पूर्वं वृक्षाणां समष्टिः वनमित्युक्तं, तथैव वनानां समष्टिः एकं महद्वनम् इति यथा लोके भवति, यथा वा अवान्तरजलाशयानां समष्टिः एकः महान् जलाशयः, तद्वदत्र महाप्रपञ्चः अपि भवति। एवम् अत्र सृष्टिः भवति। ब्रह्मणः आत्मनः जगत्कारणत्वम् उक्तं, तथैव आकाशादारभ्य ब्रह्माण्डपर्यन्तं सर्वेषाम् उत्पत्तिः एतावत्पर्यन्तम् उक्ता। तेन अत्र अध्यारोपः इति यः विषयः आरब्धः, वस्तु ब्रह्म तत्र अवस्तुनः एतादृशस्य प्रपञ्चस्य आरोपः भवति इति। सामान्यतया ब्रह्मणि कस्य आरोपः भवति इति, प्रपञ्चस्य, सम्पूर्णप्रपञ्चस्य एव आरोपः भवति इति एतावत्पर्यन्तम् उक्तम्। इतः परं विषयः वर्तते, इदानीं प्रत्यगात्मनि इदम् अयम् आरोपयति इति विशेषतः उच्यते। इदानीम् इतावत्पर्यन्तं सामान्यरूपेण सर्वमपि जगत् ब्रह्मणि आरोपितम् इति प्रपञ्चस्य विषये उक्तम्। इतः परम् अत्र आरोपस्यैव विशेषप्रकारः उच्यते। विशेषरूपेण आत्मनि कस्य आरोपः भवति इति। आत्मा कः इत्यस्मिन् विषये दार्शनिकानां मध्ये मतभेदाः सन्ति। सर्वेषाम् ऐकमत्यं तु नास्ति। सर्वैः आत्मा अस्ति इति तु अङ्गीक्रियते, अस्माभिः अपि आत्मा अनुभूयते। अहम् इत्यनेन अस्माभिः आत्मा अनुभूयते, किन्तु अहम् इति प्रत्ययस्य, अहमिति अनुभवस्य विषयः कः इत्यस्मिन् विषये विप्रतिपत्तिरस्ति। तत्र दार्शनिकानाम् ऐकमत्यं नास्ति, मतभेदानि सन्ति। एवम् अत्र आत्मा कः इत्यस्मिन् विषये एव इतः परं विचारः क्रियते। तत्र आरोपः कथं भवति इति आदौ उच्यते, पुनः तस्य खण्डनमपि अस्ति। अतिप्राकृतस्तु आत्मा वै जायते पुत्रः इत्यादि श्रुतेः स्वस्मिन्निव स्वपुत्रेऽपि प्रेमदर्शनात् पुत्रे पुष्टे नष्टे च अहमेव पुष्टो नष्टश्चेत्याद्यनुभवाच्च पुत्र आत्मेति वदति। इदानीं क्रमशः उच्यते अतिप्राकृतः। अतिप्राकृतः नाम अतिप्राकृताः इत्युक्ते स्थूलबुद्धयः जनाः इत्यर्थः। अत्यन्तं स्थूलतया चिन्तयन्ति, सूक्ष्मरूपेण ये विचारं न कुर्वन्ति, तादृशाः ते किं वदन्ति, आत्मा वै जायते पुत्रः इति किञ्चित् श्रुतिवाक्यमस्ति। अस्य वाक्यस्य आपाततः अर्थः कः? पुत्रः आत्मा, आत्मा इत्यनेन स्वयम् इत्यर्थः। पिता एव, आत्मा एव पुत्रः इति अनेन वाक्येन आपाततः कश्चन अर्थः प्रतीयते। स्वयं पिता एव पुत्ररूपेण जायते इत्यर्थः। नाम पितुः एव कश्चन अंशः पुत्रः इति। एतत् एतादृशं श्रुतिवाक्यं प्रमाणरूपेण प्रदर्श्य एते किं कथयन्ति, अत्र पुत्रः कः, आत्मा कः इति चेत् पुत्रः इति अनेन वाक्येन सिद्धं। तेन अत्र आत्मा पुत्रः इति एतेषां मतम्। अहमित्यनेन यः आत्मा अनुभूयते सः पुत्रः। एते अत्यन्तं स्थूलबुद्धयः जनाः इति अत एव उक्तम्। पुनः तत्र
युक्तिः अपि एते एवमस्ति इति कथयन्ति स्वस्मिन्नेव स्वपुत्रेऽपि प्रेमदर्शनात्। यथा सर्वेषां स्वस्य विषये तु प्रीतिः भवति, आत्मनः विषये सर्वेषां प्रीतिः भवति, तद्वत् पुत्रेऽपि प्रेमदर्शनात् पुत्रस्य विषयेऽपि अस्माकं महती प्रीतिः भवति। पुत्रे पुष्टे नष्टे च अहमेव पुष्टः नष्टश्चेति अनुभवात्। अस्माकम् अनुभवोऽपि अस्ति, यदि पुत्रस्य दुःखं भवति तर्हि अहमेव दुःखी इति स्वयं पिता दुःखम् अनुभवति, अथवा पुत्रस्य सुखं भवति चेत् अहं सुखी इति अस्माकम् अनुभवः अस्ति इति कारणात् आत्मा कः इति चेत् पुत्रः इति एते वदन्ति। एतेषां तु सुलभतया खण्डनं भवति, एतत्तु अङ्गीकर्तुं न शक्यते। पुनः अग्रे चार्वाकस्तु, चार्वाकानां मतमुच्यते। चार्वाकाः इति दार्शनिकाः एव। तत्र 6 आस्तिकदर्शनानि सन्ति, पुनः 3 नास्तिकदर्शनानि सन्ति। तत्र चार्वाकाणामपि नास्तिकदर्शनेषु अन्तर्भावः अस्ति। चार्वाकाः, जैनाः, बौद्धाः एतेपि दार्शनिकाः, किन्तु एतेषां नास्तिकदर्शनम् इत्युच्यते। वेदस्य प्रामाण्यं नाङ्गीक्रियते इति कारणात् तेषां मतमुच्यते स वा एष पुरुषो अन्नरसमय इत्यादि श्रुतेः। आदौ एते तु वेदस्य प्रामाण्यं नाङ्गीकुर्वन्ति, किन्तु वादसमये वक्तुं शक्यते उपनिषत्सु एव अथवा वेदेषु एव एतादृशं किञ्चित् वाक्यमस्ति, स वा एष पुरुषो अन्नरसमयः इति वाक्यमस्ति। एतेषां तु मतम् आत्मा कः इति चेत् देहः, स्थूलशरीरमेव आत्मा इति चार्वाकाणां मतम्। एतदपि प्रसिद्धमेव। एते श्रुतिवाक्यमपि दर्शयन्ति पुरुषः, एषः यः पुरुषः, पुरुष इत्यनेन आत्मा, आत्मा कः इति चेत् अन्नरसमयः, अन्नमयः इति पूर्वमपि पञ्चकोशेषु अन्नमयकोशः उक्तः। अन्नमयः नाम स्थूलशरीरं, स्थूलशरीरमेव आत्मा इति एतेषां मतम्। पुनः तत्र युक्तिः अपि अस्ति इति वदन्ति। प्रदीप्तगृहात् स्वपुत्रं परित्यज्यापि स्वस्य निर्गमदर्शनात् इति एतेषां मते युक्तिः। अत्र किमुच्यते, प्रदीप्तगृहात् स्वपुत्रं परित्यज्यापि। इदानीं यदि एतादृशः कश्चन प्रसङ्गः भवति चेत्, कश्चित् सपरिवारं गृहे अस्ति, किन्तु अकस्मात् तत् गृहम् अग्निना प्रदीप्तं भवति। इदानीं अधिकः समयः नास्ति, यदि गृहात् बहिः नागच्छति तर्हि अयमपि दग्धः भवति। अतः अन्येषां परिवारस्य रक्षणं कर्तुं समयः नास्ति। अतः तादृशप्रसङ्गेषु अस्माभिः किं क्रियते, अथवा कश्चित् किं करोति, स्वयम् अन्येषां रक्षणं कर्तुं समयः नास्ति, पुत्रस्य वा भार्यायाः वा रक्षणं कर्तुं न शक्यते इति कारणात् स्वयं तु आदौ बहिरागच्छति। तेन किं ज्ञायते, आत्मनि एव स्वस्य विषये एव महती प्रीतिरस्ति इति ज्ञायते। उपनिषत्सु अपि उच्यते आत्मनस्तु कामाय सर्वं प्रियं भवति। यत्किमपि प्रियं भवति, अस्माकं कृते धनं प्रियं भवति अथवा गृहं भवेत् इत्युच्यते, पुत्रादीनां विषयेपि प्रीतिः भवति। सर्वं किमर्थं भवति, तेन मम सुखं भवति। यदि प्रभूतं धनमस्ति, तेन धनविषये प्रीतिः नास्ति, धनेन मम सुखं भवति इति। यत्किमपि भवतु आत्मार्थमेव सर्वम्। अतः आत्मनि एव अस्माकं महती प्रीतिरस्ति इति एतेषां चार्वाकाणामपि अयमेव सिद्धान्तः। तर्हि सः आत्मा कः इति चेत् शरीरमेव आत्मा इति अत्र युक्तिरपि प्रदर्शिता। पुनः अनुभवः अपि अस्ति, स्थूलोऽहं कृशोऽहम् इत्यादि अनुभवाच्च। अहं स्थूलः, अहं कृशः इत्युच्यते, अहमित्यनेन आत्मा उच्यते। पुनः अहं स्थूलः इति कथनेन स्थूलत्वं तु शरीरे अस्ति, अथवा अहं कृशः इत्यत्र कृशत्वं शरीरे अस्ति। इदानीम् अहं कृशः इति कथनेन अहम् इत्यनेन शरीरस्यैव परामर्शः भवति। अतः अहं प्रत्ययस्य विषयः देहः अथवा शरीरम् इति अस्माकम् अनुभवेनापि ज्ञायते इति वदन्ति। स्थूलशरीरम् आत्मा इति एतेषां मतम्। अपरश्चार्वाकः, अन्ये केचन चार्वाकाः कथयन्ति, ते द्वे प्राणाः प्रजापतिं पितरम् एत्य ब्रूयुः इत्यादि श्रुतेः इन्द्रियाणाम् अभावे शरीरचलन अभावात् काणोऽहं बधिरोऽहम् इत्याद्यनुभवाच्च इन्द्रियम् आत्मा इति वदति
इन्द्रियमेव आत्मा इति एतेषां मतं। तत्र पुनः श्रुतिवाक्यं दर्शितं प्राणाः प्रजापतिं पितरम् एत्य ब्रूयुः इति काचित् उपनिषत्सु कथा वर्तते। प्राणाः इत्यनेन अत्र पञ्चप्राणाः, प्राणापान इत्यादि प्राणाः नोच्यते। प्राणाः नाम अत्र इन्द्रियाणि, चक्षुरिन्द्रियम् इत्यादि सर्वाणि इन्द्रियाणि। तेषां मध्ये परस्पर कलहः भवति। अस्माकं मध्ये कः श्रेष्ठः इति कलहस्य विषयः निर्णयः न भवति। अतः ते प्रजापति यः भवति गुरुः तस्य समीपं गच्छन्ति, सः निर्णयं करोति इत्यादिकं कथा अस्ति। अत्र किं ज्ञायते, प्राणाः परस्पर कलहं कुर्वन्ति, पुनः गच्छन्ति, तत्र गत्वा पृच्छन्ति इत्यादि रूपेण यथा चेतनानां व्यवहारः भवति तथा इन्द्रियाणां विषये उक्तम्। अतः इन्द्रियाणि चेतनानि इति अनेन वाक्येन ज्ञायते। पुनः आत्मापि चेतनः, इन्द्रियाणामपि अत्र चेतनत्वम् उक्तम्। पुनः युक्तिरपि अस्ति, इन्द्रियाणाम् अभावे शरीरचलन अभावात्। यदि इन्द्रियाणि कार्यं न कुर्वन्ति, यदि इन्द्रियाणां व्यापारः न भवति, तर्हि शरीरेपि कापि चेष्टा न भवति। यदि चक्षुरिन्द्रियं कार्यं करोति तदानीमेव किमपि द्रष्टुं शक्यते। ज्ञानेन्द्रियैः ज्ञानं भवति, कर्णेन्द्रियैः कर्मेन्द्रियैः क्रिया भवति। अतः इन्द्रियाणाम् अभावे शरीरचलन अभावात् शरीरे कापि चेष्टा न भवति इति कारणात् युक्तिरस्ति। पुनः काणोऽहं बधिरोऽहम् इत्यादि अनुभवोऽपि अस्ति। काणः अन्धः यः भवति सः काणः इत्युच्यते। अहम् इत्यनेन आत्मनः परामर्शः, तेन बधिरोऽहम् इत्यत्रापि तथैव। इन्द्रियस्य यः दोषः सः अहमित्यनेन तस्य परामर्शः क्रियते। अतः अत्र अहं प्रत्ययस्य विषयः इन्द्रियम् इति एतेषां मतं। पुनः अन्येषां मतमुच्यते, अपरः चार्वाकः अन्योन्तरात्मा प्राणमय इत्यादि श्रुतेः प्राणाभावात् प्राणाभावे इन्द्रियादि चलन अयोगात् अहम् अशनायावान् अहं पिपासावान् इत्यादि अनुभवाच्च प्राण आत्मा इति वदति। एतेषां मतं प्राणः आत्मा। अत्र प्राणः इति शब्देन प्राणवायुः उच्यते। प्राणवायुरेव आत्मा इति तत्र श्रुतिवाक्यं दर्शितम्। अन्योन्तरात्मा प्राणमयः आत्मा इति शब्दः वर्तते। प्राणमयः इति तयोः तत्र सामानाधिकरण्यमस्ति। अतः प्राणमयः आत्मा इति उपनिषत्सु उच्यते इति एतेषाम् अभिप्रायः। तत्र युक्तिः अपि अस्ति, प्राणाभावे इन्द्रियादिचलन अयोगात्। पूर्वस्मिन् पक्षे इन्द्रियाणाम् अभावे शरीरचलन अभावः इत्युक्तं, किन्तु एते कथयन्ति यदि प्राणवायुः शरीरे न भवति तर्हि इन्द्रियाणि अपि कार्यं न कुर्वन्ति। शरीरेपि कापि चेष्टा न भवति, पुनः इन्द्रियाणामपि व्यापारः न भवति। यावत्पर्यन्तं शरीरे प्राणवायुः भवति तावत्पर्यन्तमेव सः जीवति इत्युच्यते। यदा प्राणवायुः शरीरं त्यक्त्वा गच्छति तदानीं मृतः इति लोकेपि व्यवहारः अस्ति। अतः प्राणस्यैव प्राधान्यं, सः प्राण एव आत्मा। पुनः प्राणस्यैव धर्मः भवति, बुभुक्षा पिपासा इत्यादिकं प्राणस्य धर्मः। अतः अत्र अहम् अशनायावान् अहं पिपासावान् इत्यादि अस्माकम् अनुभवः अस्ति। अतः तेन तत्र अहं प्रत्ययेन प्राणस्यैव परामर्शः क्रियते। अतः प्राण आत्मा इति एतेषां मतम्। अन्यस्तु चार्वाकः अन्योन्तरात्मा मनोमयः इत्यादि श्रुतेः मनसि सुप्ते प्राणादेः अभावात् अहं संकल्पवान् अहं विकल्पवान् इत्यादि अनुभवात् च मन आत्मा इति एतेषां मतम्। एतेपि केचन चार्वाकाः एव। अन्योन्तरात्मा मनोमयः इति श्रुतिप्रमाणमस्ति। तथैव युक्तिरस्ति, मनसि सुप्ते प्राणादेः अभावात्। तत्र पुनः प्राणशब्देन इन्द्रियाणि उच्यन्ते। पूर्वं प्राणः आत्मा इति यः पक्षः उक्तः तस्य निराकरणम् एतैः क्रियते। यदा मनः सुप्तं भवति तदानीं सुषुप्त्यवस्थायां मनसः अपि व्यापारः न भवति, तदानीम् इन्द्रियाणां व्यापारः न भवति। मनः प्रक्रिया अपि तथैव अस्ति। मनसः इन्द्रियैः सह आदौ संयोगः भवति। यदि मनसा इन्द्रियं सम्बद्धं नास्ति तर्हि केनापि बाह्येन्द्रियेण ज्ञानं न भवति। चक्षुरिन्द्रियं वा भवतु, तत् मनसा सह सम्बद्धं चेदेव तेन ज्ञानं भवति। अतः मनसि सुप्ते यदि मनः कार्यं न करोति तर्हि इन्द्रियादि
प्राणादेः अभावात् प्राणादिषु चेष्टा न भवति इति युक्तिरस्ति। पुनः संकल्पवान् अहं विकल्पवान् इत्यादि मनसः ये धर्माः तत् अहं प्रत्ययेन तेषां धर्माणामेव अत्र परामर्शः क्रियते इति कारणात् मनः आत्मा इति। पुनः बौद्धस्तु बौद्धानां मतम् उच्यते, तत्रापि योगाचाराः ये भवन्ति विज्ञानवादिनः तेषां मतम् उच्यते अन्योन्तरात्मा विज्ञानमय इति श्रुतिप्रमाणम्। अत्र आत्मा विज्ञानमयः इति शब्दः वर्तते। विज्ञानमय इत्यनेन बुद्धिः उच्यते। पुनः कर्तुः अभावे करणस्य शक्त्यभावात् इति एतेषां मते युक्तिः। बुद्धेः कर्तृत्वम् उच्यते, मनः करणं। पूर्वस्मिन् पक्षे मनसः आत्मत्वम् उक्तं, मनः करणं भवति। करणस्य उपयोगः यदि कर्ता भवति चेदेव भवति, अन्यथा करणं भवति चेदपि किमपि प्रयोजनं नास्ति। अतः कर्तृत्वं तु बुद्धेः, अतः बुद्धिरेव आत्मा इति एतेषां मतं। तत्र अनुभवः अहं कर्ता अहं भोक्ता इत्यादि रूपेण प्रमाणं भवति अनुभवः, अतः बुद्धिः आत्मा। पुनः प्राभाकर तार्किकौ तु प्राभाकराः इति मीमांसकाः, पुनः तार्किकाः नैयायिकाः, एतयोः मतमुच्यते अन्योन्तरात्मा आनन्दमयः इति श्रुतिवाक्यमस्ति। इत्यादि श्रुतेः आनन्दमय इत्यनेन आनन्दमयः नाम कारणशरीरे भवति, अज्ञानमेव आनन्दमयः इत्युच्यते। तत् पूर्वमपि आगतम्, आनन्दमयकोशः इत्युच्यते। अतः अज्ञानम् आत्मा इति एतेषां मतम्। तत्र युक्तिः बुद्ध्यादीनाम् अज्ञाने लयदर्शनात्। यदा सुषुप्तिः भवति तदानीं सर्वेषामपि लयः अज्ञाने भवति। स्थूलशरीरं वा भवतु, इन्द्रियाणि वा भवन्तु, मनः बुद्धिः एतेषां सर्वेषामपि लयः अज्ञाने भवति। अतः अज्ञानमेव आत्मा इत्यत्र इयं युक्तिरस्ति। अहमज्ञः अहमज्ञानी इत्यादि अनुभवः अपि अत्र प्रमाणम्। अतः अज्ञानमात्मा इति एतौ प्राभाकरतार्किकौ वदतः। भाट्टस्तु भाट्टाः इति मीमांसकाः एव, कुमारिलभट्टः इति तेषाम् अनुयायिनः भाट्टाः, तेषां मतमुच्यते प्रज्ञानघन एव आनन्दमय इत्यादि श्रुतेः सुषुप्तौ प्रकाश अप्रकाश सद्भावात् मामहं न जानामि इत्याद्यनुभवाच्च अज्ञानोपहितं चैतन्यम्। पूर्वस्मिन् पक्षे अज्ञानमात्मा इति उक्तं, किन्तु अज्ञानं तु जडम्। एतैः किमुच्यते अज्ञानोपहितं यत् चैतन्यम् इति आत्मनः चेतनत्वम् एतैः उच्यते, किन्तु अज्ञानोपहितं यत् चैतन्यम् आत्मा इति एतेषां मतं। तत्र प्रज्ञानघन एव आनन्दमयः, आनन्दमयः इति शब्दः अपि अत्र वर्तते, तेन अज्ञानं सूचितं भवति। पुनः प्रज्ञानघन इति अस्ति, नाम चेतनः इति प्रज्ञानघनशब्देन ज्ञानस्वरूपः अथवा चेतनः इत्यर्थः सूचितः भवति। प्रज्ञानघन एव आनन्द ज्ञानस्वरूप इति अस्माभिः उच्यते, किन्तु एतेषां मते चेतनः इत्यर्थः प्रज्ञानघनशब्देन उच्यते। इत्यादि श्रुतेः सुषुप्तौ प्रकाश अप्रकाश सद्भावात्। सुषुप्तौ ज्ञानमपि भवति अज्ञानमपि भवति। पूर्वस्मिन् मते केवलम् अज्ञानं भवति, अज्ञाने सर्वेषां लयः भवति इत्युक्तं, किन्तु ज्ञानमपि सुषुप्तौ भवति। अज्ञानविषयकं ज्ञानं सुषुप्तौ भवति। अत एव अस्माकं एवं सुषुप्तिविषये परामर्शः भवति, सुखमहमस्वाप्सं न किञ्चिदवैदिशम् इति। अहं किमपि न ज्ञातवान् इति ज्ञानं तु भवति, ज्ञानस्य विषयः अज्ञानम्, अज्ञानविषयकं ज्ञानं सुषुप्तौ भवति। अतः प्रकाशोऽपि भवति पुनः अप्रकाशोऽपि भवति, ज्ञानमपि भवति अज्ञानमपि भवति इति अत्र युक्तिः। मामहं न जानामि इत्यनेनापि तथैव, ज्ञानं तु अस्ति एव, ज्ञानस्य विषयः अज्ञानम्, अहं मां न जानामि इत्याद्यनुभवाच्च अज्ञानोपहितं चैतन्यमात्मा इति एतेषां मतम्। अपरः बौद्धः शून्यवादिनः, एते माध्यमिकाः बौद्धाः, एतेषां मतम् असदेव इदमग्र आसीत् इत्यादि श्रुतेः। एतत् श्रुतिप्रमाणं, नाम एतेषां सर्वेषां श्रुतिवाक्यानाम् आपाततः अर्थं स्वीकृत्य अत्र एतानि मतानि अत्र उक्तानि। सर्वेषामपि श्रुतिवाक्यानां तात्पर्यभूतः अर्थः कः, तत्र प्रकरणं किं, प्रसङ्गः कः इत्यादिकं
पश्यामश्चेदेव तस्य वाक्यस्य तात्पर्यभूतः अर्थः कः इति ज्ञायते। किन्तु एतैः एवमेव कानिचन वाक्यानि अत्र उदाहृतानि सन्ति। एतेषां वाक्यानाम् अर्थः वस्तुतः भिन्नः भवति। तत् प्रसङ्गवशात् तत् प्रकरणबलेन तदस्माभिः ज्ञातव्यम्। किन्तु इदमपि किञ्चित् वाक्यमस्ति उपनिषत्सु, छान्दोग्ये एव अस्ति। असदेव इदमग्र आसीत्। इदं नाम जगत् अग्र इत्युक्ते सृष्टेः पूर्वम्, अग्रे सृष्टेः पूर्वम् असदेव आसीत्। असत् इत्यनेन अभावः इत्यर्थः, शून्यम् इत्यर्थः। अतः इदं सर्वमपि जगत् सृष्टेः उत्पत्तेः पूर्वं शून्यमासीत्। अतः शून्यमेव जगतः कारणम्। अतः शून्यमेव एतेषां मते आत्मा इत्युच्यते। तत्र युक्तिः अपि उच्यते सुषुप्तौ सर्वाभावात्। सुषुप्तौ किमपि न भवति इति, अभावेव भवति, शून्यमेव भवति इति अनुभवः। सुषुप्तौ युक्तिः सुषुप्तौ नासम् इति उत्थितस्य स्व अभाव परामर्शः इति अयम् अनुभवः। सुषुप्तौ अहं नासम् इति अनुभवः, शून्यस्य अनुभवः भवति अथवा अभावः तदानीं भवति इति अत्र अनुभवः अपि प्रमाणम् इति एते दर्शयन्ति। एवं शून्यम् आत्मा इति एतेषां मतम्। इतः परम् एतेषां खण्डनं क्रियते। समयः समाप्तः। श्वः पुनः पश्यामः। खण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारम् आश्रये भीष्टसिद्धये। महोदयः अस्माकम् अतीव सम्यक् रूपेण सरलरूपेण स जगत्प्रपञ्च इति विषये व्याख्याने अवबोधितम्। अतः महोदयान् कृते हार्दिकं धन्यवादं वितनोमि। इदानीम् अस्माकं व्याख्यानकार्यक्रमे अस्मिन् अस्माकं विश्वविद्यालयस्य कुलपतिवर्यः मान्यः डॉक्टर प्रह्लाद आर् जोशी महोदयः उपस्थितः अस्ति। अतः महोदयः भगवान् बसुभिः आशीर्वचनाभिः च अस्माकम् उपकृताः कुर्वन्तु इति। सीमा धन्यवाद ज्ञापनं कारयतु। इदानीं धन्यवाद ज्ञापनाय अस्माकं सर्वदर्शन विभागस्य शोधछात्रा दीपशिखा भगिनीं निवेदयामि। सर्वेभ्यः नमो नमः। आदौ अहं कुमार भास्कर वर्मा संस्कृत पुरातन अध्ययन विश्वविद्यालयस्य सर्वदर्शन मंथन परिषदेन आयोजिता अस्य व्याख्यानमालायाः मुख्यवक्तारूपेण विद्यमानेभ्यः डॉक्टर श्रीकर जी.एन. महोदयेभ्यः सश्रद्धम् आन्तरिकं धन्यवादं विज्ञापयामि। आचार्य अतीव सुष्ठुतया सरलतया वेदान्तदर्शनस्य पञ्चीकरणम् इति गुरुत्वपूर्णविषये अवबोधितं वर्तते। आचार्याणां मुखारविन्दे वेदान्तशास्त्रस्य ज्ञानं सम्प्राप्य वयं सर्वे उपकृता स्म। अतः आचार्याणां चरणकमले पुनः पुनः धन्यवादः कुसुमाञ्जलिं समर्पयामि। अवसरेऽस्मिन् अस्माकं कुमार भास्करवर्मा संस्कृत पुरातन अध्ययन विश्वविद्यालयस्य कुलगुरवः आचार्य प्रह्लाद आर् जोशी वर्याः अपि सन्ति। अतः अत्र समागत्य अस्माकम् उच्चा अपि वर्धिता। आचार्येभ्यः अपि धन्यवादः। तथा च अस्माकं मुख्य संयोजकः सर्वदर्शन विभागस्य विभाग अध्यक्ष डॉक्टर रंजीत कुमार तिवारी महोदयेभ्यः अपि अहं धन्यवादं विज्ञापयामि। अस्य व्याख्यानमालायाः सञ्चालकत्वेन विद्यमानायै सीमा वर्मन् महोदयाय अपि धन्यवादः। तथा च मङ्गलाचरणकर्ते गिरिराज शर्माय अपि धन्यवादः। अत्र ये गुरुचरण आचार्याः तथा च शोधछात्राः प्राक्तनछात्राः
विद्यार्थिनः च सन्ति तेभ्यः सर्वेभ्यः अपि धन्यवादाः। तदनन्तरम् एका सूचना अपि अस्ति। अत्र यत् पाठनं भवति व्याख्याने तस्य पुनः प्रचारणम् अस्माकं यूट्यूब् चैनल् मध्ये अपि प्राप्यते। चैनल् अस्ति सर्वदर्शनम् @KBVSASU। अतः तत्र गत्वा पुनः पाठस्य लाभं स्वीकुर्वन्तु। तत्र चैनल् अपि कृपया सब्स्क्राइब् शेर् कुर्वन्तु। धन्यवादः। इदानीं शान्तिमन्त्रेण अस्य व्याख्यानस्य समापनं भवति। धन्यवादः। भवतीं कृते अपि धन्यवादः वितनोमि। इदानीं शान्तिमन्त्रेण अद्य व्याख्यानस्य समाप्तः जायते। अतः कल्याणमन्त्रनं पठिष्यति अस्माकं विश्वविद्यालयस्य सीमा। सर्वदर्शनविभागस्य। अस्तु महोदय। सीमा कुलपति महोदय सन्ति अस्माभिः। अस्तु महोदय। इदानीं महोदय सन्ति वा? आमां। वदतु। अधुना अस्माकं व्याख्यानकार्यक्रमे अस्मिन् अस्माकं विश्वविद्यालयस्य कुलपतिवर्यः मान्यः डॉक्टर प्रह्लाद आर् जोशी महोदयः उपस्थितः अस्ति। अतः महोदय भवान् अस्माकं स्ववचोभिः आशीर्वचनाभिः च अस्माकम् उपकृतः कुर्वन्तु इति। सर्वेभ्यः नमस्काराः। अद्य पञ्चीकरणविषये विशेषरूपेण अत्र व्याख्यानं कृतं। पञ्चीकरणस्य कुत्रचित् मया दृष्टं क्रीडारूपेणापि जनाः क्रीडन्ति पञ्चीकरणं। पञ्चभूतानि पञ्चतत्त्वानि एतत् सर्वं स्वीकृत्य कथं तेषां संयोगेन अस्य प्रपञ्चस्य विस्तारः भवति इत्यादि विषये क्रीडापि काचित् अस्ति। तदस्माकं मम इदानीमपि स्मरामि, मम मात्रा तद् दीपावली इत्यादि सन्दर्भेषु ते क्रीडन्ति स्म। नाम क्रीडामाध्यमेनापि पञ्चीकरणं, नाम यथा वयं कन्नडभाषायां श्रीकर् महोदयपि जानाति, पगडे आट इति वदति। तत्र यानि तत्र क्रीडनकानि भवन्ति तद् एकैकस्य प्रतीकं पञ्चभूतानां प्रतीकत्वेन स्वीकृत्य क्रीडा अपि भवति। तत्र महोदयेपि जानाति, सोदे मध्ये वादिराजतीर्थः इति कश्चन महान् यतिः आसीत्। 20+ वर्षाणि आसीत् सः। तेन एषा पञ्चीकरणक्रीडा इति काचित् क्रीडा, नाम क्रीडाद्वारा, नाम लर्निङ्ग् बै डूयिङ्ग् यथा उच्यते, लर्निङ्ग् बै प्लेयिङ्ग् तद् कृतमस्ति। तद् लभ्यते अपि, उपलभ्यते अपि। तद्वारा अपि अस्माभिः ज्ञातुं शक्यते। सुखेन महोदयेन अद्य विशेषरूपेण चार्ट् द्वारा सम्यक् रूपेण आदौ मया तद् दर्शितं, तदनु व्याख्यानं कृतम्। एवं रूपेण यदि व्याख्यानानि भवन्ति, वेदान्तशास्त्रम् अपि अवश्यमेव सुग्राह्यं भवति, सर्वेपि अवगच्छन्ति। विषयः यद्यपि श्रवणेन कठिनमिव भाति, परन्तु पाठनशैली कारणतः तत्सर्वमपि सरलं भवति। अतः पुनरेकवारं श्रीकराय विश्वविद्यालयपक्षतः अभिनन्दनं समर्पयामि। एवं सोत्साहेन सर्वेपि छात्राः आन्तं यावत् स्थित्वा शृण्वन्तः सन्ति। एतद् यूट्यूब् मध्ये रेकार्ड् भवति इत्यतः पुनः पुनः श्रोतुम् अवसरः अस्ति। अहं सर्वेभ्यः निवेदनं करोमि, छात्रेभ्यः एकवारं श्रुतवन्तः गुरुमुखात् पुनः पुनः तस्य निधिध्यासनं भवद्भिः करणीयं, मननं करणीयं, निधिध्यासनं, येन वेदान्तशास्त्रे भवतां प्रवेशः सुष्ठु भवति। अतः पुनः एकवारं सर्वेभ्यः धन्यवादः। धन्यवादः आचार्य। अधुना कल्याणमन्त्रेण व्याख्यानस्य समाप्तः जायते। अतः कल्याणमन्त्रनं पठिष्यति अस्माकं विश्वविद्यालयस्य सर्वदर्शनविभागस्य शोधछात्रायाः टीकादेव्याः सुपुत्री बिन्धजा पख्ले। सा इदानीं केवलं द्वितीयकक्षायां पठन्ती अस्ति। अतः शान्तिपाठः कर्तुम् अहं तां निवेदयामि। नमो नमः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामय, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। नमो नमः। नमः। धन्यवादः। धन्यवादः। नमो नमः।